गणेश पूजा ओम गजाननाय नमः ओम गणाध्यक्षाय नमः ओम विघ्नराजाय नमः ओम विनायकाय नमः ओम द्रुमकाय नमः ओम प्रमुखाय नमः ओम शृंगाय नमः ओम कृत्ये नमः ओम सुमुखाय नमः ओम दृष्टज्ञाय नमः दृष्टज्ञे नमः महागणपते नमः महान्याय नमः महाकालाय नमः महाबलाय नमः देरम्बाय नमः लंबजटाय नमः स्वर्गीयाय नमः महादाराय नमः महावीराय नमः महाशूराय नमः मान्याय नमः महार्वाय नमः परमत्वाय नमः प्रतिमाय नमः प्रज्ञाय नमः विज्ञाय नमः विघ्नकारे नमः विघ्नस्त्रे नमः विश्वेश्वराय नमः त्रिपटते नमः श्रीपते नमः कृपते नमः शृंगारे नमः सिद्धवत्सराय नमः शिवप्रदाय नमः शौचाय नमः मलसाय नमः बलाय नमः बलवत्ताय नमः भावताय नमः पूर्णवर्णाय नमः पूर्णेशाय नमः शुक्लेशाय नमः अग्रगण्याय नमः अग्रपूजाय नमः अग्रग्रामीण नमः मकरस्थाय नमः ओम नामिस्त्राय नमः ओम सर्वस्थाने नमः ओम सर्वस्त्रे नमः ओम श्री गणपति अष्टोत्तर शतनामनि पूजां समर्पयामि। जय बोलो गणेश महाराज की जय, जय बोलो गणेश महाराज की जय, जय बोलो गणेश महाराज की जय। प्रचोदया हस्तो प्रचोदया मुखं समर्पयामि शुद्ध स्थानं समर्पयामि शुद्ध स्थानानन्तरम् आचर्यं समर्पयामि आचर्यं समर्पयामि आचर्यं समर्पयामि शुद्ध आचर्यं समर्पयामि शुद्ध आचर्यं समर्पयामि। वस्त्रार्थं पुष्पान् समर्पयामि अवर्णार्थं पुष्पान् समर्पयामि गन्धानि दुग्धानि कुङ्कुमान् समर्पयामि गन्धस्कोपचन्द्रं समर्पयामि नाना परिमल धूपं समर्पयामि धूपं समर्पयामि धूपदीपान्तरं समर्पयामि धूपदीपान्तरं समर्पयामि नैवेद्यं समर्पयामि नैवेद्यं समर्पयामि नैवेद्यं समर्पयामि। ओम श्री स्वामी श्री स्वामी ओम प्राणाय स्वाहा ओम यमनाय स्वाहा ओम मृदानाय स्वाहा ओम ब्राह्मणाय स्वाहा ओम मध्यमध्य उदकपानं समर्पयामि मध्यमध्य उदकपानं समर्पयामि ताम्बूलार्थं पुष्पान् समर्पयामि ताम्बूलार्थं पुष्पान् समर्पयामि ताम्बूलार्थं पुष्पान् समर्पयामि ताम्बूलार्थं पुष्पान् समर्पयामि। रोज ब्रह्मण्येश्वर स्वामी की रोज ब्रह्मण्येश्वर स्वामी की ओम स्कंदाय नमः ओम ध्रुवाय नमः ओम शृंगाय नमः ओम पारणेत्राय नमः ओम पिंगलाय नमः ओम उत्कुसुरे नमः ओम सिद्धाय नमः विष्णुज्ञाय नमः ओम सिद्धिधराय नमः विषप्रजम्माय नमः तारसुरसम्माय नमः अशोभमद्दाय नमः मत्ताय नमः प्रमत्ताय नमः उन्नताय नमः सुरसरसिद्धे नमः देवसेनापते नमः प्रज्ञाय नमः कृपले नमः भक्तवत्सलाय नमः उमासुताय नमः शक्तिधराय नमः कुमाराय नमः कांचराय नमः शैन्याय नमः ओम अग्निजन्माय नमः विशाखाय नमः शंकरात्मजाय नमः शिवसाम्ने नमः घनसाम्ने नमः सन्नत वीरांजनेय स्वामी की सीतारामांजनेय स्वामी की पंचमुख आंजनेय स्वामी की पंचमुख आंजनेय स्वामी की अपतांजनेय स्वामी की अपतांजनेय स्वामी की वीरादि वीरने वीरादि वीरने वीरांजनेय वीरादि वीरने रमणीगणे वीरांजनेय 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 पंचमुख आंजनेय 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 जय सीतारामचंद्र मूर्ति की जय सीतारामचंद्र मूर्ति की जय सीतारामचंद्र मूर्ति की जय सीतारामचंद्र मूर्ति की जय। ओम श्री स्वामी ओम श्री स्वामी स्वामी ओम प्राणाय स्वाहा ओम पादो प्रचोदया हस्तो प्रचोदया मुखं समर्पयामि मुखं समर्पयामि स्थानं समर्पयामि स्थानं समर्पयामि सर्वेदा वस्त्रार्थं पुष्पान् समर्पयामि अवर्णार्थं पुष्पान् समर्पयामि गन्धानि उदान् कुङ्कुमान् समर्पयामि गन्धानि उदान् कुङ्कुमान् समर्पयामि नाना परिमल धूपं समर्पयामि दीपांतरं समर्पयामि दीपांतरं समर्पयामि। माता కూడా సీనియర్ నాన్ పండుగ మాత కూడా
సీల్ చేయకుండా 4 పనులు ఉన్నాయి కదా ఇలాంటిగా దేవునికి 4 జరిపేటట్టుగా లేదు 6 ఉన్నాయి 6 ఉంటాయి దిప్పు కింద పడకుండా లాస్ట్ డే ఆ సామి అది ఊడిపోయింది అది లేట్ అయితే వచ్చేసింది ఓసారి రావాలి సార్ మీరు అది పాయింట్ షార్ట్ మానేసుకోవడం తర్వాత కొట్టుకోవడం అంతేనట మళ్ళీ ఇప్పుడు పోయి మళ్ళీ ఎక్కించుకోవాలి కదా మళ్ళీ అందరూ వేసేది సరే जय बोलो गणेश महाराज की सुब्रमण्येश्वर स्वामी की श्री स्वामी श्री स्वामी सुतने बांधव ने रक्षक ने ఊరి అది ఏం లేదు పూలు ఓం శ్రీ స్వామి శరణమయ్యి పుష్పాన్ని సమర్పయామి స్వామి పాదం పూజయామి పూజయామి పూజ పూజయామి అమృతధరాయ నమః గంగే పూజయామి జగన్మోహనాయ నమః బ్రాహ్మణ్ పూజయామి ఉత్తమైవాయ నమః గురుం పూజయామి గణేశాయ నమః గంగే పూజయామి అజయనాయ నమః దివ్యం పూజయామి దర్శనాయ నమః నామం పూజయామి వరదాయ నమః पूजयामि माणिक्य गणपाय नमः गौरव पूजयामि मंत्र रूपाय नमः सत्यनाम पूजयामि दुर्पकरणाय नमः मानंदजीवाय नमः दुर्गाय नमः विष्णुप्राय नमः श्री हरिहरसुता अय्यप्प स्वामी नमः अंग पूजां समर्पयामि अंग पूजां समर्पयामि अंग पूजां ఇక్కడ వేస్తాం దీపం అఖండం స్వామి लास्ट स्वामी पदम बल की ओम श्री स्वामी महाशास्त्रे नमः शास्त्रे नमः शास्त्रे नमः महाबलाय नमः शास्त्रे नमः शास्त्रे नमः शास्त्रे नमः तेजस्वे नमः गणाधिपाय नमः गणपतये नमः गणपतये नमः महाद्भुताय नमः महारक्षाय नमः अग्रगण्याय नमः महागुणाय नमः रूपाय नमः शंकराय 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 नमः नेत्राय नमः शंकराय नमः शांतकाय नमः आदिपाय नमः दशमुखाय नमः गुरुप्रियाय नमः माधवाय नमः गणेशाय नमः शास्त्रे नमः माधवेशाय नमः महासर्वभूषिताय नमः महाशीराय नमः अधीराय नमः शास्त्राय नमः सूत्राय नमः जन्माय नमः गणपतये नमः गणपतये नमः शास्त्राय नमः शास्त्राय नमः गणपतये नमः शेखराय नमः अद्वैताय नमः आंजनेयाय नमः गणेशाय नमः गणेशाय नमः गणपतये नमः रंगाय नमः रंगाय नमः स्वामी नमः स्वामी नमः विद्याय नमः शिवाय नमः गणपतये नमः गणेशाय नमः गणेशाय नमः गणेशाय नमः ते नमः दीपाय नमः शास्त्राय नमः रूपाय नमः रूपाय नमः भक्ताय नमः भक्ताय नमः भक्ताय नमः भक्ताय नमः शिवाय नमः निताय नमः निताय नमः निताय नमः ते नमः दीपे नमः प्राणे नमः ते नमः रूपाय नमः भक्ताय नमः भक्ताय नमः धर्मधराय नमः ते नमः ते नमः भगवाय नमः भक्ताय नमः भक्ताय नमः कृष्णाय नमः ते नमः जय नमः जय नमः भक्ताय नमः रूपाय नमः ते नमः भगवते नमः समर्पयामि
స్వామి శరం కూర్చున్నాను ఒక్కరు మొక్కల మీద పడితే ఇలా ఒక్క రోజు